तस्य पूर्वे समुद्रे योनिरेतो वा अश्वयो भूत्वा देवानवहत्सादि गन्धर्वानर्वासुरानश्व मनुष्यान् समुद्र एवास्य बन्धः समुद्रो योनिः ॐ सर्वाभिरेवैनं देवताभिरुद्धरति यावदीवै देवतास्ता सर्वावेदविब्राह्मय सर्वस्वभवति रात्रौत्तमार्भवति सर्वस्याप्यै सर्वस्य सिद्धे सर्वमेव तेन आप्नोति सर्वं जयति। ॐ त्रीणि पदा पदा त्रीणि त्रीणि पदा विवे पदा त्रीणि त्रीणि पदावि पदा विवे पदा पदा अश्वः भूतेन कन्याः सबक्तैधम् अक्षः उपेते देवान् अपसेच्च दोषः पाशः एतो वनस्पतिः देवलोकविदेवान् लोकम्। హలో మిమ్మల్నే యోయో టీవీ యాప్ డౌన్లోడ్ చేసుకున్నారా? ఇంకా లేదా? మీ యాప్ స్టోర్కి వెళ్ళి వెంటనే డౌన్లోడ్ చేసుకోండి.